तर्हि वयं चिन्तितवन्तः संक्षेपरामायणस्य ये श्लोकाः सन्ति अग्रिमाः सर्वैः एकैकेन एव तस्य निरूपणं कर्तव्यमिति, तेषां निरूपणं कर्तव्यमिति। कः क्रमः इति स्मरन्ति वा? तथैव अत्र वाट्साप् मध्ये अपि अस्ति। एकनिमिषम्। सर्वे स्मरन्ति खलु? हा, तत्र प्रथमः अग्रिमः गुरुमहोदय, सत्यं सप्तमः अस्ति वा गुरुमहोदय? कस्यचित् दूरवाणीतः ध्वनिः शब्दः आगच्छति, स्टैटिक। ये न वदन्ति कृपया म्यूट कुर्वन्तु। इदानीमपि अस्ति। गुरुमहोदय भवान् अपि एकवारं म्यूट करोतु। भवतः दूरवाणीतः एव शब्दः आगच्छति। अस्तु, तर्हि कृपया म्यूट करोतु। संजय महोदय, अहम I am doing the 14th. सत्यं। सप्तमश्लोकतः आरप्स्यामहे। अस्तु, गुरुमहोदय कृपया। म्यूट मध्ये अस्ति महोदय। न, आमां दृश्यते। एकनिमिषं, किन्तु तत्र जूम करोतु कृपया किञ्चित्। जूम करोतु अथवा अन्यत् फिट करोतु। किं कर्तव्यम्? 100% अस्ति, तत्र फिट टू विजिबल कर्तुं शक्नोति। न महोदय, न श्रुतवती एव। तत्र स्टैटिक अपि अस्ति भवतः दूरवाणीतः। भवान् स्पीकर मध्ये एव वदति वा महोदय? स्पीकर कृपया मा स्थापयतु। बहु हेडफोन अस्ति वा? Yeah, it's good now. आमां, तत्र भेदः तु अस्ति। आम्, प्रायः तत्र आमां सम्यक् एव अस्ति महोदय। स्क्रीन् ऑप्शन न दृश्यते। चेंज लेआउट। प्रेजेंट नौ प्रथमं। प्रेजेंट नौ कृतवान् वा महोदय? आम्, एंटायर स्क्रीन न द्रष्टुं शक्नोति। इदानीम् अस्ति। नाउ गुड। इदानीं किं कर्तव्यम्? इदानीं दृश्यते वा? आम्,
इदानीं 100% इति अस्ति किल तत्र ड्राप् डौन् मध्ये फिट् टु विसिबल् इति कर्तुं शक्नोति चेत् किञ्चित् बृहत् भवति। Mahoday, this is good enough. Let's go. अस्ति वा? हा हा Astu. अहं द्रष्टुं न अस्तु। It's okay. दृश्यते वा सर्वैः? आम् आम् महोदय। अस्तु अस्तु तर्हि आम् महोदय। अग्रे सरतु महोदय। अस्तु, श्लोकः अस्ति बहवद्दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः वने वक्ष्याम्यहं बुद्ध्वा तैर्युक्तः श्रूयतां नरः। पदच्छेदः बहवः दुर्लभाः च एव ये त्वया कीर्तिताः गुणाः मुने वक्ष्यामि अहं बुद्ध्वा तैः युक्तः श्रूयतां नरः। पदपरिचयः अस्ति बहवः बहु शब्दस्य उकारान्त पुल्लिंग प्रथमा विभक्ति बहुवचनान्त पदं। दुर्लभाः तत्र मुद्रणं दोषमस्ति। दुर्लभाः दुर्लभः दुर्लभ इति प्रातिपदिकम् अस्ति। अकारान्त पुल्लिंग प्रथमा विभक्ति बहुवचनान्त पदं च अव्ययपदम् एव अव्ययपदं ये यद् शब्दस्य दकारान्त पुल्लिंग प्रथमा विभक्ति बहुवचनं त्वया युष्मद् शब्दस्य सर्वनाम शब्दस्य पुल्लिंग शब्दस्य तृतीया विभक्ति एकवचनं। कीर्तिताः कीर्तितः कीर्तित इति प्रादिकम् अस्ति। कीर्तिताः अकारान्त पुल्लिंग प्रथमा विभक्ति बहुवचनं। गुणाः गुणः शब्दे अस्ति अकारान्त पुल्लिंग प्रथमा विभक्ति बहुवचनं। अनन्तरं मुने ईकारान्त पुल्लिंग संबोधन एकवचनं। वक्ष्यामि वच् धातु ग्लट् लकार उत्तम पुरुष एकवचनम्। अहम् अस्मत् सर्वनाम पुल्लिंग प्रथम शब्दस्य प्रथम विभक्ति एकवचनं। बुद्ध्वा त्वा प्रत्ययम् अव्ययम् अस्ति अव्ययपदम् अस्ति। तैः तद् दकारान्त पुल्लिंग शब्दस्य तृतीया विभक्ति बहुवचनं। युक्तः अकारान्त पुल्लिंग प्रथम विभक्ति एकवचनं। श्रूयतां शु धातोः लोट् भावे प्रयोगः तत्र प्रथम पुरुष एकवचनं। नरः अकारान्त पुल्लिंग प्रथम विभक्ति एकवचनान्त पदम्। आकांक्षा अस्ति अहम् एकनिमिषं तस्मात् पूर्वं कस्यापि किञ्चित् प्रश्नः अस्ति वा कश्चन? अहम् इति त्रिषु लिङ्गेषु एव किल पुल्लिङ्ग इत्येव इति नास्ति किल? सन्दर्भानुगुणं वक्तव्यम्। अत्र कः वदति अहमिति? पुल्लिङ्ग प्रथम एकवचनम् अस्मत् शब्दस्य। न अस्मिन् सम्भाषणे अहमिति कः वदति? नारदः वा वाल्मीकिः वा? दर्शयतु महोदय। न श्लोके जनद्वयमेव खलु? दर्शयतु महोदय अत्र जनद्वयमेव वाल्मीकिः अथवा नारदः। नारदः वदति। तर्हि पुल्लिङ्गः। नारदः वदति। तर्हि पुल्लिङ्गः अपि पुल्लिङ्गमेव। सत्यं सत्यं। स्पष्टं वा? आम्। अन्यः प्रश्नः? सर्वम् अवगतं वा सर्वैः? स्वयमेव किं वक्तव्यम् इत्यस्यैव चिन्ता मास्तु। नो चेत् अहमेव प्रश्नान् पृच्छामि। उत्तमं महोदय। उत्तमं। श्रूयताम् इत्यस्य रूपं पुनरेकवारं वदतु महोदय। लोट् लकार भावे प्रथम पुरुष एकवचनं श्रूयताम्। अहं चिन्तयामि लोट् इति न लोट् वा? किं भवेत् तर्हि लोट् नास्ति चेत्? लिङ्ग्। तर्हि अत्र गतसप्ताहे वयं दृष्टवन्तः। आम् क्षम्यताम्।
सत्यं तावदेव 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 या तर्हि लोट् एव किन्तु अत्र भावे इति कथम् उक्तवान् महोदय भावे विधिर्लिङ्ग अस्ति तत्र न न भावे इति कथा भवति कर्तरिप्रयोगः कर्मपदं नास्ति आम् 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 हा तर्हि श्रुधातुः सकर्मकः वा अकर्मकः वा इति द्रष्टव्यं सकर्मकः हा सकर्मकः अस्ति चेत् तद् भावे न भवति आम् आम् सत्यं कर्मणि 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 तावदेव सः एव कश्चन दोषः अन्यत् सर्वं बहु उत्तममस्ति सर्वं भवता उक्तमस्ति बहु उत्तमतया अग्रे सरेम आकाङ्क्षा वदतु महोदय आकाङ्क्षा अहं वक्ष्यामि कथं वक्ष्यामि बुद्ध्वा वक्ष्यामि तं वक्ष्यामि वाल्मीकिं वक्ष्यामि वाल्मीकिः किं क्रियतां वाल्मीकिः श्रूयतां कं श्रूयतां नरः श्रूयतां कीदृशः नरः श्रूयतां बहवः दुर्लभाः गुणाः कीर्तिताः तैः युक्तः नरः श्रूयताम् उत्तमं तर्हि केन श्रूयतां कर्मणि प्रयोगे कर्तृपदस्य तृतीया भवति केन श्रूयताम् आम् आम् केन श्रूयताम् इत्यत्र किं भवेत् उत्तरं नारदेन श्रूयताम् न कः वदति साक्षात् नारदः एव वदति खलु नारद हा तर्हि श्रूयताम् इति सः कं वदति वाल्मीकिं वदति वाल्मीकिं वदति तर्हि श्रूयताम् इत्यस्य तत्र केन श्रूयताम् इति कथं वा वदामः केन श्रूयताम् श्लोकः श्रूयताम् बुद्ध्या श्रूयताम् तथा न बालकः ग्रन्थं पठति आम् तस्य कर्मणि किं भवति बालकेन ग्रन्थः पठ्यते सत्यं तर्हि अत्र श्रूयताम् इति कर्मणि प्रयोगः सत्यं तर्हि तस्य वाल्मीकया श्रूयताम् आम् वाल्मीकिना आम् आम् नो चेत् भवता भवानी इति चिन्तयित्वा भवता इत्यपि सत्यम् उत्तमम् अग्रे सरेम अन्वयः अन्वयः अस्ति नारदः वदति वाल्मीकिं हे मुने अहं बुद्ध्वा वदामि वक्ष्यामि किं वक्ष्यामि त्वया ये बहवः दुर्लभाः गुणाः कीर्तिताः तैः युक्तः नरः श्रूयताम् उत्तमं त्वया श्रूयताम् किं श्रूयताम् ये बहवः दुर्लभाः गुणाः कीर्तिताः तैः युक्तः नरः कम् अस्ति तं श्रूयताम् कः अस्ति कः अस्ति कर्मणि प्रयोगे कर्मणः प्रथमा विभक्तिः भवति सः श्रूयते तत्र बालकेन ग्रन्थः पठ्यते नरः श्रूयताम् कीदृशः नरः युक्तः नरः तर्हि अस्मिन् वाक्ये त्वया इति पदं कुत्र अन्वेति त्वया कुत्र अन्वेति इत्युक्ते किं महोदय अत्र श्लोके क्रियापदेन अन्वेति वा कुत्र अन्य केन पदेन अन्वेति तस्य सम्बन्धः कर्मणि भवति तत्र तर्हि चिन्तयतु श्रूयताम् इत्यस्य पुरुषः कः प्रथमपुरुषः एकवचनं तर्हि त्वया इत्यस्य पुरुषः मध्यमपुरुषः खलु आम् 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 तर्हि त्वया इति श्रूयताम् इत्यत्र न अन्वेति स्पष्टं वा परन्तु तत्र किमपि सम्बन्धः नास्ति कर्तरि मध्ये वा त्वया सह श्रूयतां मया सह श्रूयताम् श्रूयताम् इति प्रथमपुरुष एकवचन यथा भवान् उक्तवान् कर्मणि प्रयोगः आम् आम् सत्यं तर्हि अत्र तत्र भवता भवति त्वया स्थाने प्रायः
एकनिमिष अत्र न न न न तथा न चिन्तव्यम् अत्र प्रथमपुरुषः इति कर्मणः सन्दर्भे एव अत्र नरः श्रूयताम् नरः इति प्रथमपुरुष रूपेण अत्र आगच्छति नरः श्रूयताम् नरः श्रूयताम् आम् तस्य वचनं किम् एकवचनं सत्यं हा तर्हि अत्र त्वया इत्यस्य कुत्र अन्वेन सम्बन्धः भवति इत्युक्ते त्वया कीर्तिताः ये बहवः दुर्लभाः गुणाः त्वया कीर्तिताः तैः युक्तः नरः श्रूयताम् कुत्र कीर्तिताः त्वया पूर्वस्मिन् श्लोके सत्यं वाल्मीकिः प्रश्नान् पृच्छति खलु प्रश्नरूपेण एव सः बहु कीर्तिं करोति कीदृशः नरः इत्यस्य विषये बहूनि विशेषणानि वाल्मीकिः प्रश्नरूपेण एव वदति स्मरन्ति वा सर्वे प्रश्नेषु तत्र प्रायः 17 विशेषणानि सन्ति खलु तर्हि दुर्लभाः गुणाः कीर्तिताः त्वया तैः युक्तः नरः श्रूयताम् प्रश्नम् अग्रे पदार्थः नरः तत्र श्रूयतां भवति त्वया तत्र कीर्तिता सम्बन्धं भवति आम् कीर्तितः इत्यस्य किं रूपम् अग्रे प्रायः अस्ति व्याकरणविषये तर्हि अग्रे सरेमः पदार्थः वदतु पदार्थः द्रष्टव्यः मुने महर्षे अहम् एव तत्र सत्यं तस्य किञ्चित् आवश्यकं नास्ति किमपि न प्राप्तवान् बुद्ध्वा बुद्धिपूर्वक वक्ष्यामि वदिष्यामि कथयिष्यामि वा वदिष्यामि त्वया भवता उत्तमं ये एव तत्र अव्ययपदमस्ति बहवः अनेके गुणाः अनेके बहवः दुर्लभाः सुलभेन न लब्धाः दुर्लभाः सुलभतया सुलभतया सुलभता स्त्रीलिङ्ग अस्ति लता लतया सुलभता सुलभतया न लब्धा सुलभतया न लब्धाः गुणाः सद्गुणाः कीर्तिताः उक्ताः अस्तु तैः गुणैः सद्गुणैः उक्तैः गुणैः युक्तः सम्पन्नः केपेबल् उत्तमम् नरः मानवः श्रूयतां शृणोतु कृपया उत्तमम् महोदय मानवः अत्र नकारम् एवं भवति वा यथा लिखितमस्ति सम्यक् वा तथैव आमामां तावदेव निर्दर्शनम् अत्र बहवो दुर्लभाः तत्र व्याकरणविषये बहवः दुर्लभाः तत्र विसर्गसन्धि भवति तत्र सूत्रमस्ति ससुजुषोः रुः हसि च दुर्लभाश्चैव दुर्लभाः न एकनिमिषं ससजुषोः रुः इत्यनेन सकारस्य रेफः रेफस्य उकारः अतो रोरुप्लुता हसि च तेन वैकल्प्यं नास्ति आमां सत्यं महोदय अतो रोरुप्लुतादप्लुते अशि परे तत्रापि हसि वैकल्प्यं नास्ति अस्तु अनन्तरं स्थापयतु महोदय अग्रे दुर्लभाश्चैव दुर्लभाः चैव विसर्गसन्धि भवति ससुजुषोः रुः तदनन्तरं तत्र खर् अस्ति चैव खरवसानयोः विसर्जनीयः विसर्जनीयस्य सः तदनन्तरं स भवति स तस्य परिवर्तनं
स्तोः शुना शुः सूत्रेण तत्र शकारः भवति दुर्लभः बहु उत्तमं बहु उत्तमं चैव च ये एव वृद्धिसन्धिः भवति वृद्धिरादैश्च तत्र सूत्रः अस्ति तैर्युक्तः तैः युक्तः विसर्गः सन्धि सचुजुषोः रुः एव तत्र रेफस्य आगमनः भवति उत्तमं वक्ष्याम्यहं वक्ष्यामि अहं यण् सन्धिः अत्र दोषमस्ति यण् सन्धिः इको यण् अचि तत्र भवति कीर्तिता गुणाः कीर्तिताः अधिकगुणाः तत्र विसर्गस्य लोपः अस्ति विसर्गसन्धि अत्र भवति चतुर्षोः रुः भोग भोग भो भगो तस्य सूत्रस्य भो भगो अघो अपूर्वस्य योः अशि अशि परे लोपः अशि परे तदनन्तरं लोपः शाकल्यस्य उत्तमं बहु उत्तमं तावदेव महोदय अस्तु उत्तमं तर्हि अत्र अन्यत् किमपि नास्ति कीर्तितः इति क्तप्रत्ययान्तरूपं कीर्तितः समस्तपदं किमपि अस्ति वा तत्र एकनिमिषं कीर्तितः आम् कीर्तयति कीर्तधातुः प्रायः आमां पश्यतु एकवारम् अष्टाध्याय्यां कीर्तयति इत्यस्य अन्वेषणं करोतु एकवारं दृश्यते वा हाँ दृश्यते आम् कीर्तयति इति स्थापयतु पूर्वम् आम् नास्ति वा दीर्घ अस्ति वा? दीर्घ अस्ति दीर्घ भवेत् आम् आम् दोषः चिरादिगणस्य धातुः तस्मात् कारणात् निच् दृश्यते मध्ये कीर्तयति तस्य सेट् धातुः तस्मात् कारणात् ईकारः आगच्छति मध्ये तप्रत्ययात् पूर्वं कीर्तितः इति भवति पठ पठितः अत्र कीर्तितः तप्रत्ययान्तरूपं तप्रत्ययान्तरूपं वा आम् आमाम् तथैव अन्यः बुद्ध्वा इति किं रूपं बुद्ध्वा त्वाक् प्रत्ययन्तः भवति सत्यं धातुः कः बुद् धातुः सत्यं बुद्ध्वा प्रत्ययः तत्र तकारस्य अन्यत् अनन्तरं सन्धिकार्यं भूत्वा दकारः भवति अन्यानि कार्याणि सन्ति तत्र तथैव युक्तः तप्रत्ययः यथा कीर्तितः तथैव युज् धातुः युज् धातुः तत्र युज् त युक्तः भवति जकारस्य क भवति अत्र यानि सन्धिकार्याणि सन्ति खलु तत्र तानि प्रक्रियानुगुणं भवति तेषां विषये वयं न पठितवन्तः अस्माकं सन्धिविषये यत् पठनम् अभवत् तत्तु केवलं वर्णमेलने किं भवति इति सामान्यप्रक्रिया का अस्ति तस्मिन् विषये स्पष्टं वा वर्णमेलनं भवति चेत् सन्धि हल् सन्धिः विसर्गसन्धिः यत् सन्धिः इति किं भवति इति अस्माभिः पठितमस्ति किन्तु अत्र पश्यतु युज् अस्ति धातुः अनन्तरं त आगच्छति युज् योगः तः तर्हि जकारस्य स्थाने ककारः केन अभवत् इति भिन्नः प्रश्नः तत्र अन्ये अपि नियमाः सन्ति अन्यानि सूत्राणि सन्ति वयं तेषां पठनं न कृतवन्तः युज् त इत्यस्य त एव अवशिष्यते जकारस्य लोपः भवति तत्र न जकारस्य ककारः भवति अत्र केवलं त भवति लशक्व तद्धिते इत्यनेन ककारस्य लोपः भवति अत्र जकारस्य क आगच्छति जकारस्य महोदय ककार कुत्वं भवति
कथं भवति इति प्रश्नः वा? आम् तत्र अन्यानि सूत्राणि सन्ति। चोः कुः नाम्ना सूत्रम् अस्ति एकम्। चोः कुः इति अन्यत् सूत्रमस्ति। अत्र अष्टाध्यायी अस्ति चेत् एकवारं तत्र गच्छतु महोदय, पुनरेकवारं। प्रक्रिया अवसरे यानि सूत्राणि कार्यं कुर्वन्ति तेषां विषये अनन्तरं पठिष्यामः दीर्घतया। तत्र चोः कुः इति स्थापयतु। सूत्रपाठे गच्छतु। हा, किं चो स्थापयामि? चोः कुः, चो न हो न चो च सत्यं। चोः विसर्ग स्थापयतु। अस्ति वा? चोः विसर्ग स्थापयित्वा एंटर करोतु। किमपि नास्ति। नास्ति वा? एकनिमिषम्। अष्टाध्याय्याम् अस्ति महोदय, अहं प्रेसेंट करोमि इदानीं। न सूत्रसङ्ख्या वदतु महोदय। सूत्रसङ्ख्या अस्ति 8th अध्याये द्वितीयपादे 8 to 30 इति। आम् तदेव तत्र स्थापयतु। 8 to 30 30 एंटर। चोः कुः तदेव। तर्हि अत्र पश्यतु। त्वज् त्वा दत्तमस्ति खलु। अत्र द्वितीयम् उदाहरणं त्यग् त्वा। तत्र जकारस्य झल् वर्णे परे चोः कुः इत्यनेन गकारः भवति। गकारस्य खरीच इत्यनेन ककारः भवति। ओके वणिज वणिग वणिक् वणिज न तत्र जस्त्वम् अस्ति, केवलं झलां जस्वन्ति अस्ति। नो महोदय, बट ककार कवर्ण कवर्ग आगच्छति जकारस्थाने। जकारस्य वणिज् इत्यस्य क वा? वणिग एंड देन वणिक्। जकारस्य ककार तत्र झल् वर्ण नास्ति खलु परे। अवसाने महोदय। अत्र अवसानस्य नास्ति अत्र। पश्यामः, तत्तु अन्यत् भिन्नमस्ति उदाहरणम्। अत्र किं भवति इति अत्र पश्यन्तु। त्यज् त्वा तथैव युज् क्त समानमेव। अत्र झल् वर्णे परे चोः कुः इत्यनेन च छ ज, तर्हि तत्र यथासङ्ख्यं गकारः। गकारः अस्ति चेत् तस्य पुनरेकवारं खरीच इत्यनेन प्रथमवर्णः ककारः। तर्हि चोः कुः इति बहुवारं कार्यं करोति, बहु प्रसिद्धः अस्ति। अस्तु, तर्हि मम आशयः कः अस्ति इत्युक्ते प्रक्रियायाम् अन्यान्यपि सूत्राणि आगत्य कार्यं कुर्वन्ति। तस्य वयम् अध्ययनं न कृतवन्तः। वर्णमेलने सामान्यतया यानि सूत्राणि सन्ति तानि एव वयं पठितवन्तः। अस्तु, अन्यः अत्र समासस्य विषये किमपि नास्ति विशेषः इति दृश्यते। अत्रापि दत्तं नास्ति। अन्यः प्रश्नः? नो चेत् अग्रे सरेम। अग्रिमः कः? मम अस्ति। जे के महोदय, आं कृपया शेर् करोतु। गुरु महोदय, अपलोड योर वर्जन प्लीज, प्रेषयतु। अस्तु महोदय। आं, सर्वान् लिङ्क् प्रेषयतु महोदय। उत्तमम्। दृश्यते वा? जी, आमां दृश्यते। उत्तमम्। श्लोकमस्ति इक्ष्वाकुवंश प्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धृतिमान् वशी। द्युतिमान् धृतिमान् द्युतिमान् धृतिमान् वशी। पदच्छेदः अस्ति इक्ष्वाकुवंश प्रभवः रामः नाम जनैः
श्रुतः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी। उत्तमम्। पदपरिचय इक्ष्वाकुवंश प्रभवः अकारान्त पुल्लिंग प्रथम एकवचनं समस्तपदम्। रामः अकारान्त पुल्लिंग प्रथम एकवचनं। नाम इति संशयः अस्ति महोदय। नाम नाम अव्ययम्। प्रातिपदिकं न अस्ति। न अत्र अव्ययमस्ति। अव्ययमस्ति वा? अव्ययम्। अत्र नाम इत्युक्ते नाम नाम्नि नामानि एतादृशं नास्ति, तथा नास्ति। तथा नास्ति। आम्। कॉल्ड बाय, नोन एज, तावदेव। कथं जानीमः महोदय? अत्र सन्दर्भानुगुणम्। अत्र अर्थं पश्यन्ति चेत् तत्र स्पष्टं भवति। रामो नाम जनः। रामो नाम रामो नाम कश्चन। रामः नाम कश्चन जनः। उदाहरणम् अत्र पश्यन्तु विद्यामहोदय। रामः नाम कश्चन जनः। अत्र नाम इत्यनेन किं सूचितमस्ति? रामः सूचितमस्ति। हा, तर्हि नाम इति राम इत्यस्य विशेषणमस्ति वा अत्र? नास्ति खलु। रामः नाम कश्चन जनः। तर्हि सामान्यतया अन्यानि अपि वाक्यानि सन्ति। कोऽपि किञ्चित् वदति चेत् किं नाम इति पृच्छामः चेत् किं नाम इत्युक्ते किं वदति भवान् किं वदति इत्यपि साधारणवाक्यानि सन्ति। अत्र नाम इति अव्ययम्। नाम्ना प्रसिद्धः इति तस्य अर्थः। नाम्ना प्रसिद्धः। जनैः अकारान्त पुल्लिंग तृतीय बहुवचनं। श्रुतः अकारान्त पुल्लिंग प्रथम एकवचनं। नियतात्मा नियतात्मन् प्रातिपदिकं नकारान्त पुल्लिंग प्रथम एकवचनं। महावीर्यः अकारान्त पुल्लिंग प्रथम एकवचनं। द्युतिमान् द्युतिमत् प्रातिपदिकं तकारान्त पुल्लिंग प्रथम एकवचनं। धृतिमान् धृतिमत् तकारान्त पुल्लिंग प्रथम एकवचनं। वशी अहं सर्च् कृतवान् परन्तु न जानीमः। वशी कीदृशं पदम् अस्ति इति चिन्तयतु एकवारं। वशी विशेषणमस्ति रामस्य। सत्यं। तर्हि एतादृशं पदम् अस्माभिः दृष्टमस्ति वा पूर्वम्? ईकारान्त बहूनि पदानि दृष्टानि अस्माभिः। ईकारान्त पुल्लिंग प्रथम एकवचनं। प्रथमपुरुष। सत्यं। योगिन्वत्, योगीवत्। योगिन्। करी करिणो करिणः। योगी योगिनो योगिनः। योगी योगिनो योगिनः। तर्हि प्रातिपदिकं वशिन् नकारान्त। सत्यं। नपुंसकं वा? न नकारान्त। पुल्लिङ्गमेव। सन्धि अस्ति। इक्ष्वाकुवंश प्रभवः रामः। तस्य प्रथम सोपानम् अस्ति इक्ष्वाकुवंश प्रभवः रामः। ससजुषोः रुः निमित्तम् इक्ष्वाकुवंश प्रभवः रामः। अतोर्वर प्लुतातप्ते इक्ष्वाकुवंश प्रभवौ रामः। आद्गुणः गुणसन्धि इक्ष्वाकुवंश प्रभवो रामः। बहु उत्तमम्। अत्र खरवसानयोर्विसर्जनीयः किमर्थं न भवति? रकारः अस्ति। कर्मदे नास्ति वा? नास्ति। रामः राम तथैव। तावदेव। उत्तमं। तावदेव। जनैः श्रुतः। एतत् ससजुषोः रुः जनैर्श्रुतः। श्लोके अपि जनैः एव अस्ति खलु?
जनैः श्रुतः श्लोके भी साक्षात् जनैः एव अस्ति। जनैः श्रुतः ओ तथा दत्तमस्ति वा? आम्। अस्तु अस्तु अस्तु। हा, शकार आगच्छति अत्र विकल्पेन विसर्गः अपि भवितुमर्हति। अस्ति वा? आमामाम्। जनैः। पश्यतु तत्र वाशरी इति अस्ति खलु? ओ वाशरी अस्ति। हा, वाशरी इत्यनेन यथा पूर्वं विसर्गः अपि भवितुमर्हति। ओ ओके। अहं स्तोः शुनाशु कृत्वा एव सत्यं सत्यम्। आमां श्लोके तथा दत्तमस्ति चेत् जनैः श्रुतः इति गृह्णामः। नो चेत् विसर्गः अपि यत्र अन्यस्मिन् पाठान्तरे केवलं विसर्गः अपि अस्ति चेदपि समीचीनमेव, तत्र न कोऽपि दोषः। अष्टमः श्लोकः खलु? परन्तु चाण्टिङ्ग् कृते शकारः आम्, सौकर्यमस्ति खलु? सत्यं सत्यं। जनैः श्रुतम् इति। आम्, शकारस्य द्विवारम् उच्चारणं, द्विवारं न, तत्र किं वदामः, एम्फसिस् अस्ति। अनन्तरं महावीर्यः द्युतिमान् तथैव तोरोरप्लुतातप्लुते आद्गुणः महावीर्यो द्युतिमान्। समासविषये अहं न जानीमः, अहं लिखितवान् इक्ष्वाको वंशप्रभवः इक्ष्वाको वंशः, परन्तु तस्य समासः अस्ति इक्ष्वाकोः वंशः। कस्य वंशः? इक्ष्वाकुः। इक्ष्वाकुः अस्ति, इक्ष्वाकोः वंशः इति प्रथमः समासः। तत्पुरुषः अस्ति। आम्, उत्तरपदार्थप्रधानः। तत्रापि षष्ठी तत्पुरुषः इति वदन्ति। किमर्थम् इत्युक्ते इक्ष्वाकोः इत्यत्र षष्ठीविभक्त्यन्तं रूपम् अस्ति पूर्वपदस्य, तर्हि तत्पुरुषः। तदनन्तरम् इक्ष्वाकुवंशः प्रभवः यस्य सः। अत्र गर्भसमासः इत्यपि वदति। प्रथमम् इक्ष्वाकोः वंशः, इक्ष्वाकुवंशः। तदनन्तरम् इक्ष्वाकुवंशः प्रभवः यस्य सः। प्रभवः इत्युक्ते किम्? प्रभवः प्रसूतः। आम्, उत्पत्तिस्थानम्। उत्पत्तिस्थानं। तर्हि यस्य उत्पत्तिस्थानम् इक्ष्वाकुवंशः सः, तर्हि अत्र प्राधान्यं कस्य? द्वयोः अपि नास्ति, अन्यपदार्थप्रधानः, तर्हि बहुव्रीहिः। स्पष्टम्? अनन्तरं नियतात्मा अस्ति, नियतः आत्मा यस्य सः। अन्यत् बहुव्रीहिः। सत्यं, तावदेव। अनन्तरं महावीर्यः। महावीर्यः, महद्वीर्यः यस्य सः, बहुव्रीहिः। तथैव। आकाङ्क्षा अस्ति, क्रियापदं श्रुतः, कैः श्रुतः, जनैः श्रुतः। जनैः किं श्रुतः? जनैः रामः नाम श्रुतः। जनैः कीदृशः रामः नाम श्रुतः? जनैः इक्ष्वाकुवंशप्रभवः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी रामः नाम श्रुतः। उत्तमं। तावदेव। अन्वयं पदार्थ अस्ति इक्ष्वाकुवंशप्रभवः इक्ष्वाकुकुले प्रसूतः। तर्हि अत्र कथं वा लिखामः? इक्ष्वाकुकुले इति पदद्वयं लेखितुं शक्नुमः वा? एकपदम् अस्ति। डैश् स्थापयतु, तत्र मध्ये हाइफन् स्थापयतु। कुले प्रसिद्धः। नियतात्मा
स्ववश आत्मा इति अहं लिखितवान् नियतात्मा इत्युक्ते आत्मा वशी स्वयवशी अस्ति स्ववशः इति चिन्तयति चेत् स्ववशः इति लिखतु। स्ववशः आत्मा इति पुल्लिङ्गपदं। स्ववशः महावीर्यः महाशूरः। उत्तमं। द्युतिमान् मरीचिनः इति। किमर्थं द्युति इत्युक्ते तस्य शैनिङ्ग् अस्ति स्प्लेण्डेड्। सत्यं सत्यं कीर्ति वा? न शैनिङ्ग् स्प्लेण्डर् मध्ये एवं पश्यामि। अत्र कान्तियुक्तः इति दत्तमस्ति। कान्ति इत्युक्ते स्प्लेण्डर्। आम् कान्तियुक्तः। एकनिमिषम्। कान्तियुक्तः। Kanti is radiance behind him. रेडियन्स् सत्यं। धृतिमान् स्थिरचेतसः वक्तुं शक्नुमः। धैर्यवान् धैर्यशाली स्थिरचेतसः स्थिरमनः इति वक्तुं शक्नुमः। स्थितप्रज्ञः तत्र किञ्चित् भेदः अस्ति। अत्र प्रज्ञायाः विषयः नास्ति, ज्ञानस्य विषयः नास्ति, करेज् अस्ति। धृति इत्युक्ते धैर्यमस्ति। धैर्यं ज्ञानं तत्र भेदः खलु। वशी स्वजितः स्वयं जितः जितेन्द्रियः इन्द्रियाणि स्वस्य वशे अस्ति यस्य। जितेन्द्रियः जितेन्द्रियः सम्यक् पदमस्ति जितेन्द्रियः। रामः नाम इति राम इति नाम कोऽपि अस्ति। वशी इति गीतायामपि आगच्छति भवान्। वशी अस्ति कुत्र अस्ति इत्युक्ते 7म अध्याये 12 श्लोकः प्रायः। अस्तु अनन्तरं रक्षामः। जितेन्द्रियः रामः नाम रामः इति नाम रामः नाम्ना प्रसिद्धः तावदेव। जनैः नरैः मानवैः यथा भवान् पूर्वं लिखितवान्। श्रुतः ज्ञातः प्रसिद्धः इति। सत्यम् उत्तमं। भावार्थः स्क्रोल् करोतु महोदय। जनैः एव दृश्यते मया। तावत् अस्तु। भावार्थ इक्ष्वाकुकुले प्रसूतः स्ववशः आत्मा महाशूरः कान्तियुक्तः स्थिरचेतसः जितेन्द्रियः रामः इति नाम नरैः ज्ञातः। आम् तर्हि एषः अयं श्लोकः प्रथमः श्लोकः यत्र नारदमुनि भगवतः रामस्य विषये वर्णनम् आरम्भीकृतवान्। एतावत्पर्यन्तं सः किमपि न उक्तवान् खलु। वक्ष्यामि इत्येव उक्तवान्। वाल्मीकिः अपि बहु विशेषणानि युक्तान् प्रश्नान् पृष्टवान्। नारदः अपि उक्तवान् अहं वक्ष्यामि इति। तर्हि अस्मिन् श्लोके एव प्रथमवारं भगवतः रामस्य उल्लेखः दृश्यते। साक्षात् तस्य नाम अत्रैव अस्ति खलु राम। स्पष्टं वा अर्थः सर्वैः? इक्ष्वाकुकुले जातः रामः नियतात्मा महावीर्यः द्युतिमान् धृतिमान् वशी सः रामः नाम जनैः श्रुतः सः। प्रश्नः वा? So swavashah, right? Is it swasya?
Can you use swasya? Swasya atma? स्वस्य इत्युक्ते Self. आम्, किन्तु स्वस्य किम्? स्वस्य वशे एव अस्ति स्वयं, सः स्ववशः इति वक्तुं शक्नुमः। Oh, okay. हा, महोदय अग्रे। अत्र जनैः श्रुतः इति नारदः उक्तवान् किल, प्रायः वाल्मीकिः अपि पूर्वमेव श्रुतवान् वा, नारदः एव प्रथमवारं श्रावयति वा रामस्य विषये? प्रायः पूर्वमपि श्रुतमस्ति इति दृश्यते। जनैः श्रुतः इत्युक्ते प्रसिद्धः इत्युक्ते प्रसिद्धः, तर्हि वाल्मीकि अपि जानाति वा? जानीयात् सः अपि। आम्, सत्यं। तर्हि अस्माकं शास्त्रे किं भवति, जानाति चेदपि पुनरेकवारं प्रश्नान् पृच्छति, किमर्थं, तेन सन्तोषः भवति। तथैव अस्माकं कृते शास्त्ररचना अपि भवति, यत् वयं पठितुं शक्नुमः। एस्पेशली महर्षेः नारद from his horse's mouth. सः पृच्छति वा कुत्रापि? No, because if he says anything, that is very precious, right? So सत्यं देवर्षि नारदः। देवर्षि नारदः। तावदेव। तर्हि अग्रे किं समाप्तं वा? स्ववशः अस्ति, स्ववशी भवेत् वा? तत्र वशी इत्यपि अस्ति। स्ववश शब्दः अस्ति, स्ववश इति साक्षात् दत्तं नास्ति श्लोके। अस्माकं कृते अवगमनं भवतु इत्यस्मात् कारणात् भवान् तत्र रचितवान् स्ववशः। स्वस्मिन् वशः, स्वस्य इति अर्थार्थे अर्थं। अर्थं तु सर्वे अवगच्छन्ति खलु? अग्रे किमपि अस्ति वा? न महोदय। तर्हि अग्रे सरेम। अग्रिमः श्लोकः कस्य? मम श्लोकः। भवति वदतु। किञ्चित् भिन्नः श्लोकः, सर्वाणि रामस्य विशेषणपदानि एव। उत्तमम्। दृश्यति वा? इदानीं दृश्यते महोदय। आम्, पठामि श्लोकम्। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसो महाबाहुः कम्बुग्रीवो महाहनुः। अत्र पदच्छेदः सन्धिः अत्र सोपाने एव कृतवती। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसः महाबाहुः कम्बुग्रीवः महाहनुः। अत्र द्वे सन्धयः स्तः। विपुलांसो महाबाहुः, विपुलांसः योग महाबाहुः। अत्र सकारः अस्ति। सकारः अस्ति चेत् ससजुषोरुः सूत्रस्य प्रसक्तिः। ससजुषोरुः तत्र सकारस्य स्थाने रेफः आगच्छति। रेफस्य स्थाने अतोरोरुप्लतादप्लुते सूत्रस्य कारणेन उकारः आगच्छति। उकारः पुनः गुणसन्धि सहायकेन ओकारः आगच्छति। विपुलांसो महाबाहुः पूर्वरूपसन्धि कारणेन
विपुलांसो अत्र विकल्पम् अस्ति विपुलांसो महाबाहु और दिस विपुलांसो महाबाहु। प्रश्नः अस्ति वा कस्यचित्? आं महोदय, अवग्रहः नास्ति अत्र। किमर्थं? परे मकार अस्ति, यदि अकार अस्ति तदा तर्हि एव अवग्रहचिह्नः आगच्छति। कथं सूत्रं किं वदति? एङ्गः पदान्तात् अति परे। अति अति नास्ति, अत् नास्ति। अति इत्युक्ते केवलम् अकारः, ह्रस्वकारः। अत् नास्ति, तर्हि तद् न भवति। विकल्पं नास्ति तत्र। तस्य सूत्रस्य प्रसक्तिरेव नास्ति। तर्हि केवलम् आद्गुणः इत्यनेन गुणसन्धिं भूत्वा विपुलांसो महाबाहुः इति। तत्र किञ्चित् उट्टङ्कनदोषः महोदय। ससजुषोरुः इत्यत्र मध्ये अवसानमस्ति। ससजुषो अवसानं रुः, एकमेव पदं नास्ति। किमर्थम् इत्युक्ते तत्र शो इत्यत्र विसर्गः अस्ति साक्षात्, तस्य लोपः भूत्वा शो इत्येव अवशिष्यते। अवग्रहः नास्ति, अवसानमेव, स्पेस्। ससजुषोरुः तावदेव कम्बुग्रीवो महाहनुः। तावदेव, उत्तमम्। अत्र पदपरिचय पदविश्लेषः एकस्मिन् सोपाने अपि कृतवती। बुद्धिमान्, मेधाविन्, बुद्धिमन्तः। बुद्धिमत् शब्दस्य तकारान्तः प्रथमा विभक्ति एकवचन पुल्लिङ्ग नामपदमस्ति। नीतिमान् इत्युक्ते नीतिमन्तः। तस्य अर्थः मेधावी इति। बुद्धिमान् इति सुबन्तपदं, प्रथमा विभक्ति एकवचनं, तस्य समानार्थकः शब्दः मेधावी, दीर्घ ईकारान्तः। मेधावी छिन्न संशयः इति भगवद्गीतामपि अस्ति। बुद्धिमन्तः समीचीनं वा? बुद्धिमन्तः इति बहुवचनरूपं तस्यैव, बुद्धिमान् इत्यस्यैव। बुद्धिमान् एव। तर्हि मेधावी इति उत्तम समानार्थकशब्दः। तावत्। एतदेव नीतिमान्, नीतिमत् शब्दस्य तकारान्त प्रथमा विभक्ति एकवचन पुल्लिङ्ग नामपदम्। उट्टङ्कनदोष। नीतिमत्। वाग्मी, वाग्मिन् शब्दस्य नकारान्त प्रथमा विभक्ति एकवचन पुल्लिङ्ग नामपदम्। उत्तमं। तत्र वागीशत्वम् अस्ति यस्य सः इति। इत्युक्ते किं, कः अर्थः तस्य? वागीशत्व इत्युक्ते प्रोफिशियण्ट्। सत्यम्। आम्, अत्र प्रशस्तवक्ता इति दत्तमस्ति एकः अर्थः। उत्तमवक्ता इति वक्तुं शक्नुमः। अस्तु। श्रीमान् इत्युक्ते भगवान् लिखितवती, अहं न जानामि। possessing vast auspiciousness is आङ्ग्ल मीनिंग अस्ति। श्रीसम्पन्नः। श्रीमत् शब्द सकारान्तः शब्दः प्रथमा विभक्ति एकवचन पुल्लिङ्ग नामपदम्। श्रीमान् लक्ष्मीवान् एव। सत्यं, तावदेव। लक्ष्मीवान् अपि। शत्रुनिबर्हणः, शत्रुहर्तः, इत्युक्ते शत्रुनाशकः। शत्रुनिबर्हणः इत्युक्ते किम्? शत्रुनाशकः, सत्यं। शत्रुनिबर्हण अकारान्त प्रथमा विभक्ति एकवचन पुल्लिङ्ग नामपदम्। तर्हि शत्रुनाशकः इति। हर्तः इति किमर्थं? हर्ता इति भवेत्। हर्ता। परन्तु पुल्लिङ्ग पदमस्ति वा?
आम् सत्यं, यथा भर्ता, हर्ता, धाता, धातृपितृहतृ एतादृशम्। आम् समस्तपदमस्ति महोदय। प्रकारान्तपदं शत्रुहर्तृ इति शत्रु तस्य प्रातिपदिकम्। शत्रुनिबर्हण समस्तपदमस्ति वा? सत्यं, समस्त एव भवति। नामपदं समस्तपदं can we put it together? आम्, सुबन्तयोः मेलनेनैव समस्तपदं भवति। अस्तु अस्तु। शत्रुः इति एकं पदं, हम्म। निबर्हण इति अन्यं पदं। निबर्हण इत्युक्ते किं? नाशनं। हम्म। नाशनं कस्य नाशनं? शत्रूणां। शत्रूणां नाशकः। विपुः इत्युक्ते शत्रुः अस्ति किल? रिपुः अस्ति, रिपुः न विपु, रिपुः, रिपुनाशकः। रिपुनाशकः। उत्तमं। विपुलां सह संस्कृत अर्थम् अहं न जानामि। आङ्ग्ले one with broad shoulders अस्ति। सत्यं, तर्हि विपुल इत्युक्ते ब्राड् इति विपुल। प्रायः अंस इत्युक्ते शोल्डर्स् अस्ति वा? द्रक्ष्यामः, पश्यन्तु एकवारं। न दृश्यते महोदय, अंसः नास्ति वा? नास्ति। अंसः, एकनिमिषं, विपुल तु स्पष्टमस्ति। अंश इत्युक्ते नास्ति, शोल्डर् अस्ति। अंशः इति शोल्डर्। ओके। आम्, मोनियर् विलियम्स् मध्ये अस्ति, अमरकोशे अपि अस्ति, कल्पद्रुमे अपि अस्ति। अस्तु अस्तु। अंसः कन्धा इति दत्तमस्ति। महाबाहुः one with long arms. I didn't know what to write there as well. दीर्घबाहुः। अकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं समस्तपदं। कम्बुग्रीवः शङ्खकण्ठः लिखितवती तत्र। ग्रीवः, कण्ठः ग्रीवः समानमेव। नास्ति वा? ग्रीवः इत्युक्ते नेक्। आम्, कम्बुकण्ठः शेल् नेक्, one like one who has a neck like a conch shell. सत्यं सत्यं। शङ्ख। कण्ठः ठकारः तत्र, न तु ठ महाप्राणः। कण्ठ अस्तु। कम्बुग्रीवः, ग्रीवः इत्युक्ते नेक्। उत्तमं। बाहुः उकारान्त अस्ति। बाहुः इति उकारान्त, सत्यं। अत्र अकारान्त दृश्यते। महाहनुः, नेक्स्ट् वन् विशालहनु। The previous one, Mahabahu. You have Ukarant. महाबाहुः उकारान्त। आम् आम् तत्र वा? महाबाहुः इति उकारान्त, सत्यं। महाहनुः अपि उकारान्त पुल्लिङ्ग प्रथमा विभक्ति एकवचनं समस्तपदम्। अत्र आकाङ्क्षाविषये मम सन्देहः अस्ति, परन्तु विशेषणानि सन्ति केवलं तत्र, किमपि न। कः बुद्धिमान्? केवलम् एकमेव प्रश्नः अत्र, कीदृशः रामः? कीदृशः रामः अत्र? अस्तु अस्तु। पुनः अन्वयः अपि किञ्चित् नास्ति। बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांशः महाबाहुः कम्बुग्रीवः महाहनुः। उत्तमम्। अन्वयः अपि तावदेव। रामः अस्ति इति स्थापनीयं तत्र। अस्तु अस्तु। वाक्यं किं भवति तत्र? रामः अस्ति, सः रामः बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांशः महाबाहुः कम्बुग्रीवः महाहनुः च अस्ति। अस्तु, तर्हि रामः अस्ति इत्यपि समीचीनम्।
भावार्थ स्पष्टमेव। तत्र समासः एतत् सर्वाणि बहुव्रीहि इति अहं चिन्तयामि। कुत्रारभ्य? शत्रु निबर्हणः, विपुलांसः, न शत्रुनिबर्हणः तत्र बहुव्रीहि कथं? नाशकः अस्ति खलु। निबर्हणः इत्युक्ते नाशकः। तत्पुरुषः अस्ति वा? हा, नाशकः उत्तरपदार्थप्रधानः खलु। नाशकः तत्र सुलभः उपायः किम् इत्युक्ते तत्र किमपि क्रियापदं स्थापयतु, तेन प्राधान्यं कस्य इति जायते। उदाहरणार्थं शत्रुनिबर्हणः गच्छति। कः गच्छति? निबर्हणः इत्युक्ते नाशकः। शत्रुनाशकः गच्छति। शत्रु गच्छति वा नाशकः गच्छति? नाशकः गच्छति। आम् आम्। कस्य नाशकः? शत्रूणां नाशकः। तर्हि तत्पुरुषः उत्तरपदार्थप्रधानः समासः। अग्रिमः विपुलांशः। तत्र किं भवति? विपुला अंशः। अंशः इति अकारान्त पुल्लिङ्गपदं रामवत्। तर्हि तत्र कति अंशाः? द्वौ। तर्हि किं भवेत्? रामः रामौ, अंशः अंसौ। ओ, द्वन्द्वः। न न न न, विपुलौ अंशौ यस्य सः। बहुव्रीहि एव। सत्यं सत्यं, बहुव्रीहि एव, किन्तु विग्रहवाक्यं कथं भवेत्? विपुलौ अंशौ यस्य सः, विपुलांसः। किमर्थं विपुलौ अंशौ? द्वौ अंशौ सन्ति, तस्मात् कारणात् स्तः, द्वौ अंशौ स्तः। कथं भवेत्? तथैव न, महाबाहुः, द्वौ बाहुः। अत्र किञ्चित् विशेषः अस्ति। बाहु इति कीदृशं पदं? लिङ्गः कः? पुरुष, पुल्लिङ्ग नास्ति। बाहुः बाहु बाहव। बाहुः, आम्, तथा वा? पुल्लिङ्ग एव। अस्तु, गुरुवत्। सत्यं। तर्हि विग्रहवाक्यं कथं भवेत्? महान्तौ बाहौ महान्तौ बाहू, गुरुः गुरु। द्वौ बाहवः, बाहू, गुरुः गुरु इति द्विवचने किं भवति? गुरुः इत्यस्य गुरु तावदेव। तर्हि महान्तौ बाहू यस्य सः महाबाहुः। तर्हि बहुव्रीहिः। अनन्तरं कम्बुग्रीवः। तस्य किं? कम्बुः इत्युक्ते शेल्। सत्यं, शङ्खः। कम्बुः। अत्र किं भवति? यस्य ग्रीवः कम्बुः इव ग्रीवा यस्य इति दत्तमस्ति। सः कम्बुग्रीवः। ग्रीवः इत्यस्य ग्रीवा इति दत्तमस्ति। अत्र ग्रीवा इति पदं भवेत् प्रायः, स्त्रीलिङ्गपदं। तर्हि बहुव्रीहि इति तु निश्चितम्। अग्रे महाहनुः। यस्य महाहनु। अत्र हनुः इति उकारान्त स्त्रीलिङ्गपदं, धेनुः इव। हनुः इति उकारान्त, धेनुः इव उकारान्त स्त्रीलिङ्गपदं। तर्हि तस्य द्विवचनं किं भवति? द्विवचनं, प्रथमाविभक्तौ। धेनुः इत्यस्य धेन्वौ अस्ति वा द्विवचने? धेनुः धेनवः।
तावदेव धेनु इत्येव दीर्घ उकारात्। तर्हि हनुः इत्यस्य हनु तावदेव। तस्य विशेषणं किम्? एका एव हनुः अस्ति चेत् अत्र विशेषणं किमस्ति? महाहनुः इति खलु? हा कथं वदामः? महान्तौ। न न न, एकवचने किं? हनुः इति स्त्रीलिङ्गपदं। महती महती, उत्तमं। महती हनुः हनु स्त्रीलिङ्ग अस्ति। स्त्रीलिङ्ग अस्ति। परन्तु अत्र महाहनुः किं कथम् आसीत् भवति? किमर्थम् इत्युक्ते महत्यो हनु यस्य सः महाहनुः। तत्र लिङ्गः भवेत्। नास्ति नास्ति, चिन्तयतु। अत्र हनुः इति यद्यपि स्त्रीलिङ्गपदमस्ति, हनुः यस्य अस्ति सः पुल्लिङ्गपदं पुल्लिङ्ग भवितुम् अर्हति खलु। कस्य हनुः? रामस्य हनुः। तस्मात् कारणात् यद्यपि हनुः स्त्रीलिङ्गपदं, समस्तप्रातिपदिकं पुल्लिङ्गं भवितुम् अर्हति। शब्दः च महाहनुः। महत्यो हनु यस्य सः महाहनुः, बहुव्रीहिः। उत्तमं। तावदेव खलु? अन्यत् पदमस्ति वा? अहं छन्दसपि कृतवती। उत्तमं, बहु उत्तमम्। I don't know how far it is correct. So, तर्हि आरम्भे तत्र तर्हि तत्र दीर् इति लिखितं खलु। तत्र यद्यपि दीर् लिखामः, प्रायः लघुगुरु इत्येव लिखतु। तस्यां कक्षायाम् अहं यद्यपि दीर् इति अहं सूचितवान्, लघुगुरुत्वं स्थापयतु। दी इत्यस्य स्थाने गु इति लिखतु, गुरुः। तृतीयां पङ्क्त्यां दीर् दीर् यत्र भवती लिखितवती तत्र गूल गूल इति लिखतु। तस्मात् गुरु लघु अत्र वयं द्रक्ष्यामः, अनन्तरं परिवर्तनं करोतु भवती। तर्हि अत्र लघु, सत्यं, तत्र ध इत्यत्र संयुक्तवर्णः, तस्मात् कारणात् प्रथमः वर्णः गुरुः, अनन्तरं लघु। उत्तमं। चतुर्थः संयुक्तपदं, तस्मात् कारणात् दीर्घः। तथैव चतुर्थाक् वर्णः दीर्घः अस्ति खलु। बुद्धिमानी एतद्वा? तर्हि तेन दीर्घत्वं भवति, गुरुत्वम्। ईकारः अस्ति, तस्मात् कारणात् गुरुः। तदनन्तरं ह्रस्व, उत्तमम्, अथवा लघुः। मा इति दीर्घः। अन्तिमपि दीर्घः। किमर्थम्? ईकारः, तस्मात् कारणात्। तर्हि गुरुः, तदपि गुरुः। अग्रे श्री दीर्घत्वं, मा दीर्घत्वं, मान् शत्रु दीर्घत्वं, तृ संयुक्तः, तस्मात् कारणात् तृतीय अपि दीर्घत्वं। चतुर्थः ह्रस्वः, पञ्चमः ह्रस्वः, उत्तमं। बर्हणः दीर्घत्वं। विसर्गसंयुक्तः, विसर्गयुक्तः अपि दीर्घः, अन्तिमः दीर्घः। उत्तमम्। अनन्तरम् अन्ये वदन्तु कोऽपि। कः करोति यस्य? युवि महोदय करोतु विश्लेषणम्। विपुलांशो महाबाहो इत्यत्र ह्रस्वदीर्घत्वं कथं सम्यक् अस्ति वा नास्ति इति वदतु। प्रथमम् ईकार, ओके, उकार दीर्घ। किमर्थं? दीर्घ उकार अस्ति, उकार दीर्घ अस्ति। दीर्घ नास्ति खलु। विपु पु अस्ति किल। ह्रस्वकार। दोषः अस्ति महोदय। उकार दीर्घ अस्ति। कुत्र? श्लोके वा कुत्र दीर्घं? श्लोके तु ह्रस्व एव अस्ति। श्लोके उकार अस्ति, परन्तु उकार तो दीर्घ अस्ति, स्वरे दीर्घस्वर अस्ति। किमर्थं दीर्घ वदति भवान्? श्लोके तु ह्रस्व एव। तस्मात् परमपि संयुक्तवर्णः नास्ति।
ऊ इति लघुरस्ववर्णाः ऊकारः लघु एव महोदय एव अस्ति। ऊकारः एव गुरुत्वं भवति आम् उकार तो ऊ एव अस्ति अत्र ऊकारः नास्ति लघुत्वमेव लघुत्वमेव ह्रस्व लघु ह्रस्व लघु अ इ उ ऋ लघुत्वमेव। तर्हि भवान् किं चिन्तयति युवि महोदय? क्षम्यतां दोषं मम दोषः। अस्तु अस्तु तर्हि ह्रस्व लांसो तत्र अग्रे तृतीयस्वर अनुस्वार अस्ति दीर्घ अस्ति तस्मात् कारणात् न ला इति दीर्घ अस्ति तस्मात् कारणात् दीर्घत्वं नो दीर्घ चेत् अस्ति अनुस्वार अपि अस्ति अनुस्वारस्य आमामां तस्मात् कारणात् अपि उत्तमम्। आम् अग्रे ओकार ह्रस्व अस्ति दीर्घ ओकारः दीर्घः अस्ति। गुरुत्वं एकार ओकार एतेषां सर्वेषां सर्वदा गुरुत्वम्। आम् गुरुत्वम्। ओके अग्रे पञ्चमं स्वरम् अकार ह्रस्व अस्ति आकार दीर्घ अस्ति अष्टम विसर्ग संयुक्त दीर्घ गुरुत्वम्। अग्रे चतुर्थपादे अकार अस्ति परन्तु तस्मिन् परे संयुक्तवर्ण अस्ति दीर्घ अस्ति। अग्रे ऊकार अस्ति ह्रस्व अस्ति किन्तु तस्य परे संयुक्तवर्ण अस्ति तेन कारणेन दीर्घ अस्ति। उत्तमम्। अग्रे ग्री इत्यत्र दीर्घ इ अस्ति इति गुरु दीर्घ वा गुरु वा किमपि स्थापयतु इदानीं। अनन्तरम् ओकारः अपि सर्वदा गुरु एव। तदनन्तरं महाहनुः पञ्चमम् अस्ति अकार ह्रस्व आकार दीर्घ अकार ह्रस्व विसर्ग संयुक्त उकार दीर्घ। उत्तमं गुरुत्वं बहु उत्तमं सर्वे जानन्ति इति दृष्ट्वा सन्तोषः जातः। अग्रे That's all, महोदय। अस्तु बहु उत्तमम्। अग्रिमः कः? स्मिता महोदय नास्ति अत्र। नास्ति वा? तर्हि तत्रापि विशेषणानि एव सन्ति। युबि महोदय। युबि महोदय सज्जः अस्ति वा भवान्? हाँ आम् महोदय 1 मिनिट्। दृश्यते वा महोदय? न दृश्यते महोदय। Present now. न दृश्यते? No. Click present now, Mahodaya. Present now. Sorry, You can share it. Someone can project also. how do I? Present now कृत्वा. Present now or share. In the bottom right this screen only present now. आगमिष्यति। तर्हि इदानीं दर्शयतु। उत्तमं वदतु महोदय। वदामि। लोकः अस्ति समसं विभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा विशालक्षो लक्ष्मीवान् शुभलक्षणः पदच्छेदः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षा
विशालाक्षः लक्ष्मीवान् शुभलक्षणः। तर्हि एकमेव तत्र दोषः महोदय, पीनवक्षाः। लोप अस्ति आम् लोप अस्ति। सत्यं, तत्र पीनवक्षाः विसर्गः अस्ति तत्र। विसर्गस्य लोपः भवति महोदय। परन्तु पदच्छेदे विसर्गसहितमेव लेखनीयम्। आमामामां पदच्छेदे पदच्छेदे सत्यं विसर्गः स्थापनीयः। ओके। पदपरिचयः अस्ति समः प्रातिपदिकं सम अकारात् प्रातिपदिकं पुल्लिंग प्रथमा एकवचन समविभक्ताङ्गः प्रातिपदिकम् अस्ति समविभक्ताङ्ग अकारान्त पुल्लिंग प्रथमा एकवचन स्निग्धवर्णः प्रातिपदिकं स्निग्धवर्ण समस्तम अकारांत पुल्लिंग प्रथमा एकवचन प्रतापवान प्रतापवत तकारांत पद पुल्लिंग प्रथमा एकवचन पीनवक्षा प्रातिपदिकम् अस्ति पीनवक्षस् समस्त पदम तकारांत पुल्लिंग प्रथमा एकवचन विशालक्ष विशालक्ष प्रातिपदिकं समस्तं पदम अकारांत पुल्लिंग प्रथमा एकवचन। तत्र पीनवक्षास् भवति महोदय, न तु पीनवक्षस्, पीनवक्षास्। ओके। वेदस्सिव किल महोदय, वेदस्वेदाः। अत्र मनस् मनाः चन्द्रमस्वत् महोदय। आमामां सत्यं, पीनवक्षस्य महोदय, क्षम्यतां, ममेव दोषः जातः, पीनवक्षस्यैव चन्द्रमस्यैव, तस्य चन्द्रमाः भवति खलु, तावदेव। तावदेव। विशालाक्षः प्रातिपदिकं विशालाक्ष समस्तम अकारांत पदम पुल्लिंग प्रथमा एकवचन लक्ष्मीवान प्रातिपदिकं लक्ष्मीवत तकारांत पदम पुल्लिंग प्रथमा एकवचन शुभ लक्षणः शुभ लक्षण समस्तम अकारांत पदम पुल्लिंग प्रथमा एकवचन। उत्तमम्। द्वे पदार्थ समः अर्थ समान समानः समविभक्तांग क्षम्यतां समविभक्तांगः सुविभाजित देह देह अस्तु। स्निग्धवर्णः तस्य अर्थस्ति उज्ज्वल रंगः प्रतापवान पराक्रमी पीनवक्षा प्रबल उरः वक्षा इति उर विशालाक्षः अत्र मम नॉट श्योर बृहद अक्षः आम् लक्ष्मीवान श्रीमान बृहत् अक्षः यस्य सः शुभ लक्षणः मंगल गुणः लक्षण इति गुणः सत्यं शुभ इति मंगल आकांक्षा तु अत्यंत सुलभ अस्ति सर्वे विशेषण अस्ति कीदृशः सः रामः कीदृश रामः सः समः समविभक्तांग स्निग्धवर्णः श्रीमान प्रतापवान विशालाक्षः लक्ष्मीवान शुभ लक्षणः। उत्तमम्। तर्हि अत्र पदार्थः यत्र वयं लिखामः तत्र समानार्थकशब्दः किमस्ति इति चिन्तयित्वा लिखामः। यथा समः इत्युक्ते समानः अस्तु भवतु,
समविभक्ताङ्गः सुविभजितदेहः यस्य सः, तर्हि सुविभजितदेहः इति समानार्थकशब्दः वक्तुं शक्नुमः। आम्, सुविभजित भवेत्, विभाजित न भवेत् प्रायः। विभजित स्निग्धवर्णः, उज्ज्वलवर्णः। अस्तु, रङ्गः इति संस्कृतभाषायाम् अस्ति वा नास्ति न जाने महोदय, हिन्दीभाषायां तु अस्ति। वर्णः इत्येव लिखतु। उज्ज्वलवर्णः। अस्तु, प्रतापवान् पराक्रमी, बहु उत्तमम्। पीनवक्षाः, प्रबल उरः, प्रबल उरः, प्रबल उरः। तत्र प्रबल उरः इत्यत्र प्रबल उरः, प्रबल उरस्कः इति भवेत्। महोदय द्रक्ष्यामि। वक्षः इत्युक्ते स्टमक् नास्ति, वक्षः इत्युक्ते वक्षस्थल इत्युक्ते यत्र लक्ष्मीः तत्र वसति तत् वक्षस्थल। उरः एव खलु? चेस्ट राइट, चेस्ट। उरः, उरः, आम् आम्, उरः, न तु उदरः। आम् आम् आम्, मम दोषः। उरः, वक्षस्थलः, उरः समानार्थकः। पीन is प्रबल right or full? पीन is पीन Broad. ब्राड् इति अस्ति खलु? आम्, उन्नत इति दत्तमस्ति। उन्नत, ब्राड्, उन्नत, महावक्षः, महावक्षः, उन्नतवक्षस्थलः। शुभलक्षणः, मङ्गलगुणः। अस्तु, उत्तमम्। आकाङ्क्षा अपि कृता अस्ति भवता। अन्यत् किम्? अन्वये तु सः इति रामः, समः समविभक्ताङ्गः, स्निग्धवर्णः प्रतापवान्, पीनवक्षः विशालाक्षः, लक्ष्मीवान् शुभलक्षणः। उत्तमं। तत्र पीनवक्षाः इति कर्तव्यं, यथा चन्द्रमाः। चन्द्रमस् इत्यस्य चन्द्रमाः भवति खलु, तथैव पीनवक्षाः। उत्तमं। तात्पर्यमपि स्पष्टमेव। व्याकरणं सुलभः अस्ति। सन्धि विभक्ताङ्गः विसर्गसन्धि कुत्र सकारसन्धि अस्ति वा तत्र? आमामां, समस्सम द्वित्वम्। अनन्तरं समविभक्ताङ्गः सवर्णदीर्घसन्धि अस्ति, समविभक्त योग अङ्गः। तर्हि सकारसन्धि इत्युक्ते किं महोदय? सूत्राणि कानि? आम्, ससुजोषो रु, खरवसानयोर्विसर्जनीयः। सकार तु खर् मध्ये अस्ति। खर् मध्ये खर् नास्ति। अस्ति सोरि, क्षम्यतां, खर् परे खर् अस्ति, खर अवसानयोः रु विसर्जनीय स। उत्तमम्। तेन सूत्रेण समस्सम् आगच्छति। तत्र वाशरी इत्यनेन विसर्गः अपि यथा पूर्वं स्थातुं शक्यते। विसर्गः भवति, नो चेत् सकारः भवति। द्वित्वं, तत्र वैकल्प्यम् अस्ति। अनन्तरं समविभक्ताङ्गः, सवर्णदीर्घसन्धिः अस्ति। तत्र समस्तपदनिर्माणार्थे किं भवति इत्यस्य चिन्ता मास्तु। समस्तपदनिर्माण अवसरे किं भवति इत्यस्य चिन्ता मास्तु। समविभक्ताङ्गः इति एकमेव पदं, समस्तपदम्।
पीनवक्षा विशालाक्षः अत्र लोपः लोपसन्धि विसर्गसन्धि किमर्थं लोपः आकार परे सूत्राणि भो भगो अगो अपूर्वस्य योषि सत्यं लोपः शाकल्यस्य हसि च हलि सर्वेषां हलि सर्वेषां सत्यं हलि सर्वेषां तेन नित्यं भवति आम्। तेन कारणेन विशालाक्षः तत्र समस्तपदं ओके तस्य विषये चिन्ता मास्तु। ओके अनन्तरं अनन्तरं समासाः सन्ति स्निग्धवर्णः स्निग्धः किञ्चित् दोषः अस्ति स्निग्धः वर्णः यस्य सः बहुव्रीहि समासः उत्तमं पीनः वक्षाः यस्य सः बहुव्रीहि समासः वक्षः भवति वा पुरः तु एकमेव खलु तर्हि वक्षः वक्षः यस्य सः वक्षः वक्षसि वक्षांसि भवेत् तर्हि पीनं वक्षः नपुंसकलिङ्गपदं वक्षः इति वक्षः मनःवत् मनस्वत् मनः मनसि मनांसि वक्षः वक्षसि वक्षांसि स्पष्टं वा आम् आं महोदय तर्हि वक्षः इति नपुंसकलिङ्गपदं तस्य विशेषणं पीनं पीनं वक्षः यस्य सः पीनवक्षाः स्पष्टम् अनन्तरं विशाल आम् शुभलक्षणं यस्य विशालाक्ष इत्यत्र किम् विशालः अक्षः यस्य सः तत्र कति सन्ति अक्षिणी द्वि तर्हि अत्र अक्षि इति अस्ति अक्षि अक्षिणी अक्षीणी अक्षुः वा अक्षी महोदय अक्षी अत्र अक्षि इत्येव गृह्णामः अक्षुः इति अस्ति चेत् विशालाक्षुः इत्यादर्शं किमपि भवेत् प्रातिपदिकम् अत्र अक्षि इति गृह्णामः अक्षि अक्षिणी अक्षीणी तर्हि विशाले अक्षिणी यस्य सः विशालाक्षः मधु मधुनि मधुनि नपुंसकलिङ्गं वा नपुंसकलिङ्गम् अक्षि अक्षिणी अक्षीणी इकारान्त नपुंसकलिङ्गम् किन्तु समस्तपदं यदस्ति तत्तु पुल्लिङ्गपदमस्ति तस्मात् कारणात् तस्य अन्तिमस्य परिवर्तनं भवति विशालाक्षः इति भवति महोदय I didn't get the प्रातिपदिकम् of अक्षः अक्षः इति अत्र दत्तं नास्ति विशाले अक्षिणी यस्य सः विशाले अक्षिणी यस्य सः अक्षिणी इति द्विवचनं सत्यं महोदय प्रातिपदिकं कः अक्षिन् भवेत् अक्षिन् न तु इकारान्त अस्ति क्षम्यतां वारि वारिणी वारिणी इत्यस्य तु इकारान्त एव आमाम् अजन्त नपुंसकलिङ्गम् एव इकारान्त एव अक्षि अक्षि मम किञ्चित् संशयः अस्ति अस्मिन् सत्यं सत्यं न तस्य विषये यद्यपि समस्तपदे ये विभक्तपदानि यानि सन्ति तेषां लिङ्गः भिन्नः भवितुमर्हति इत्यस्य विषये अनन्तरं द्रक्ष्यामः यदा समस्तप्रक्रियायां पठिष्यामः तर्हि अत्र अक्षि इति इकारान्त नपुंसकलिङ्ग दधिवत् दधि वारि तावदेव अग्रे छन्द अनुष्टुप् छन्द अहं प्रयत्नं कृतवान् शुभं शुभलक्षणः इत्यस्य किं लक्षणम् इति नपुंसकलिङ्गपदम् ओके शुभं लक्षणं यस्य सः
ओके अस्तु सत्यं शुभं लक्षणं यस्य सः शुभलक्षणः। तर्हि अत्र लिङ्गस्य वचनस्य च निर्णयं कृत्वा एव विग्रहवाक्यम्। शुभं लक्षणं यस्य सः, अत्र लक्षणम् इति एकवचनं, किमर्थम् एकवचनमेव पर्याप्तम्। किन्तु अक्ष विशालाक्ष इत्यत्र किं भवति, विशाले अक्षिणी यस्य सः, किमर्थं तत्र द्वे अक्षिणी। पीनवक्षाः इति वक्षः एकमेव, तस्मात् कारणात् पीनं वक्षः यस्य सः। स्पष्टम्? स्पष्टं अग्रिम अग्रे छन्द अनुष्टुप् छन्द कृतमस्ति वा? आम् तत्र अन्यत् कोऽपि कोऽपि शैलजा महोदय करोतु, पेम्माराजु। किं महोदय? अत्र छन्दसि प्रक्रिया समीचीना अस्ति वा नास्ति इति। ओ ओके। लघुः अकारः ह्रस्वः, महा अकारः ह्रस्वः, अकारः अकारः इकारः। अत्र इकार भा दीर्घः अस्ति। सत्यं, तस्मात् कारणात् रक्तवर्णैः लिखितमस्ति भवता। अस्तु अस्तु। Exceptions are in red, I think. That's the notation. ओके। दीर्घः गः दीर्घः भक्ताङ्गः, ता इति आकारः, दीर्घत्वं गुरुत्वं। गुरुत्वम्। अन्तिमस्य विसर्गः अस्ति, तस्मात् कारणात् दीर्घत्वं गुरुत्वं। गुरुत्वम्। इकारः दीर्घः। किमर्थं? स्निग्ध ध अस्ति। संयुक्तवर्णः अग्रिम संयुक्तवर्णः अस्ति। एतत् कारणः गुरुः अस्ति। लघुः गुरुः वर्णः इत्यत्र संयुक्तवर्णः। वर्णः आम् आम् गुरुः लघुः अस्तु। प्रतापवान्। प्रतापवान् गुरुः। किमर्थं? लघु एव। वर्णमपि पिङ्क् अस्ति। तद् भवान् लिखितवान्, किन्तु तत्र दोषः अस्ति। आम् अस्ति। ता दीर्घमस्ति। आकारः तर्हि युबि महोदय, अकारः तत्र पञ्चमः द्वितीयपादे लघु भवेत्। लघु भवति। प्र इति लघु खलु। महोदय, in color I showed, so पञ्चमं वर्ण अकारान्त अस्ति, तेन अहं लघु एव। पिङ्क् लघु अस्ति वा? पिङ्क् अपि लघु वा? ब्लाक् अपि लघु, पिङ्क् अपि लघु? No, red is guru and pink is laghu. And black and normal black is api laghu. Is all. I didn't pay attention to the first four because it doesn't affect the chant. I think he did the same way you did. You used blue for laghu, and he okay. The way I did this is that I looked at the 5th, 6th, and 7th. Okay. And in the remaining, if there was a change, I called it out. Otherwise, I left it as a red. Okay. So I changed it to red. Otherwise, I left it alone. Because the chand is only affected by 5, 6, and 7. Astu. Tari va satyam. Pratapavan. Samyak asti. Agree? तस्य किमपि नास्ति। अन्तिमे आकारः किं? वा इत्यस्मात् कारणात् वा। ओके। ईकारः
दीर्घं गुरु अकारः लघु अकारः गुरु अस्तिक्षा संयुक्तास्त्रम् आकारः इकारः लघु शा दीर्घः गुरु ला दीर्घ गुरु क्षः गुरु उत्तमम् तृतीयवर्णः तृतीयोपाध्ये पादे दीर्घः एव किल आम् गुरुः गुरु एव वक्षः इत्यत्र वकारः खलु आम् आम् ओ अस्तु रक्तवर्णः अस्तु अस्तु महोदय लघु लघु न गुरु अस्ति क्षी संयुक्तवर्णम् ईकारः गुरु आकारः गुरु उकारः लघु आकारः शुभ तत् लघु भवेत् महोदय तत्र रक्तवर्णैः यत् लिखितमस्ति चतुर्थः लघु एव पिङ्क् इस् द लघु That is a common error. I made the same error previously also. So it is lagu. No, I think wherever is using pink, it's lagu. Yeah, who is lagu everywhere. Okay. No, the pink color, I mean, pink color wherever is using, it's all lagu. Yes. So who should be lagu there? My error. Okay. Oh, okay. Okay.क्षा लकारः गुरुक्षा अस्ति संयुक्ताक्षरम् अकारः लघु णः आकारः दीर्घमस्ति गुरु अन्तिम उत्तमम् तत्र दोषः अस्ति न अन्तिमं गुरुत्वं भवेत् किन्तु भवान् तस्य विषये चिन्तां न कृतवान् इति सः उक्तवान् पञ्चमषष्ठसप्तमस्य विषये अनुष्टुप्छन्दसि येषां प्राधान्यमस्ति महत्त्वमस्ति तस्य विषये एव सः चिन्तितवान् इति उक्तवान् सः अस्तु उत्तमम् अन्यत् किमपि अस्ति वा युवि महोदय समयः जातः No, that's it महोदय that it अनुष्टुप्छन्द प्रसक्ति अस्ति अस्तु बहु उत्तमं सर्वैः बहु उत्तमं कार्यं कृतम् अन्यैः यैः न उक्तम् इदानीम् अग्रिमायां कक्षायां ते वक्तुं शक्नुवन्ति तर्हि अत्र समापयामः तर्हि अन्तिमां प्रार्थनां करोतु कोऽपि कृपया ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ नमः सर्वेभ्यः धन्यवादाः पुनर्मिलामः धन्यवाद धन्यवाद